श्रीकृष्ण कमलानाथो श्रीकृष्ण कमलानाथो वासुदेवः सनातनः वासुदेवः सनातनः वसुदेवात्मजः पुण्यो वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकीनन्दनश्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः भूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतलवाहारी मुचुकुन्दप्रसादकृत् षोडशस्त्रीसहस्रेशः त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुः गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरमर्दनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परं ज्योतिः यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामः जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानाथकोबली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर मल्लयुद्धविशारदः संसारवैरी कंसारी मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णा
कृष्णाव्यसनकर्षकः कृष्णाव्यसनकर्षकः शिशुपालशिरश्चेत्ता शिशुपालशिरश्चेत्ता दुर्योधनकुलान्तकृत दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विदुराक्रूरवरदो विश्वरूपप्रदर्शकः विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यवाक्सत्यसङ्कल्पः सत्यभामारतोजयी सत्यभामारतोजयी सुभद्रापूर्वजो विष्णुः सुभद्रापूर्वजो विष्णुः भीष्ममुक्तिप्रदायकः भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वेणुवाद्यविशारदः वृषभासुरविध्वंसी वृषभासुरविध्वंसी पकारिर्बाणबाहुकृत पकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता युधिष्ठिरप्रतिष्ठाता बर्हावतंसकः बर्हावतंसकः पार्थसारथिरव्यक्तो पार्थसारथिरव्यक्तो गीतामृतमहोदधिः गीतामृतमहोदधिः कालीयफणिमाणिक्य कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः दानवेन्द्रविनाशनः नारायणः परं ब्रह्म नारायणः परं ब्रह्म पन्नगाशनवाहनः पन्नगाशनवाहनः जलक्रीडा समासक्त जलक्रीडा समासक्त गोपीवस्त्रापहारकः गोपीवस्त्रापहारकः पुण्यश्लोकः तीर्थपादः पुण्यश्लोकः तीर्थपादः वेदवेद्योदयानिधिः वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्व सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः ग्रहरूपी परात्परः जय बोलो श्रीकृष्ण परमात्मकी जय। ಇಲ್ಲಿಯವರೆಗೂ ಶ್ರೀಕೃಷ್ಣ ಪರಮಾತ್ಮನ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಗಳನ್ನು ನಾವು ಕೇಳಿದ್ದೇವೆ.